फलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमे सन्तुष्टः सततं योगी कृतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्योगं भक्तः समे प्रियः अदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यति अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्री महादेव जय सिन्धुयीश मङ्गलम् श्रीमङ्गलं शिकारमङ्गलं सिद्धबुद्धमुक्तरूपात्ममङ्गलं महामङ्गलं वकारमङ्गलं वागधीरभवितकरब्रह्ममङ्गलं यामङ्गलं यकारमङ्गलं यथा तत्त्वपरिज्ञानवेद्यमङ्गलम् ॐ मङ्गलं ओङ्कारमङ्गलम्।